ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇದು ಶ್ರೀ ದಿವಾಕರ ದೇವರ, ಅಂದರೆ ಸೂರ್ಯದೇವರ ಅತ್ಯಂತ ಪ್ರಿಯವಾದ ದಿನ. ನಾನು ಯಾಕೆ ಹೀಗೆ ಹೇಳ್ತಿದ್ದೇನಂದ್ರೆ, ಇವತ್ತು ವೃಶ್ಚಿಕ ಸಂಕ್ರಾಂತಿ. ಸಂಕ್ರಾಂತಿಯ ದಿನದಂದು ಶ್ರೀ ಸೂರ್ಯದೇವರನ್ನು ಆರಾಧಿಸಿದರೆ 11,000 ಪಟ್ಟು ಅಧಿಕ ಫಲ ಲಭಿಸುತ್ತದೆ. ಈ ಸಂಕ್ರಾಂತಿಯ ಇನ್ನೊಂದು ವಿಶೇಷತೆ ಅಂದ್ರೆ, ಈ ಸಂಕ್ರಾಂತಿ ಸೂರ್ಯದೇವರ ದಿನವಾದ ಭಾನುವಾರದ ದಿನ ಬಂದಿದೆ. ಹಾಗಾಗಿ ಇವತ್ತು ನಾವು ದಿವಾಕರ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಮತ್ತು ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ 11,000 ಪಟ್ಟು ಅಧಿಕ ಫಲ ಸಿಗ್ತದೆ. ಪಾಪಗಳು ನಾಶವಾಗಿ ಪುಣ್ಯ ಫಲಗಳು ವೃದ್ಧಿಯಾಗುತ್ತವೆ, ಅನಿಷ್ಟಗಳು ದೂರವಾಗುತ್ತವೆ, ನವಗ್ರಹ ದೋಷ ಪರಿಹಾರವಾಗುತ್ತದೆ, ಗೆಲುವು ದೊರೆಯುತ್ತದೆ, ಮನಸ್ಸು ಶುದ್ಧವಾಗುತ್ತದೆ ಮತ್ತು ಜೀವನದ ಅಂಧಕಾರ ದೂರವಾಗುತ್ತದೆ. ಇವತ್ತು ಬೆಳಿಗ್ಗೆ ಸ್ನಾನ ಮಾಡುವ ನೀರಿಗೆ ಗಂಗಾಜಲ ಅಥವಾ ತುಳಸಿಯ ನೀರನ್ನು ಹಾಕಿ ಸ್ನಾನ ಮಾಡಿ. ನಂತರ ಪೂರ್ವ ದಿಕ್ಕಿಗೆ ಮುಖ ಮಾಡಿ ಸೂರ್ಯದೇವರಿಗೆ ಗಂಧ, ಅರಶಿನ, ಕುಂಕುಮ, ಅಕ್ಷತೆ ಹಾಗೂ ಹಳದಿ ಹೂವು ಮಿಶ್ರಿತ ಜಲವನ್ನು ಅರ್ಪಿಸಿ. ಜಲಾರ್ಪಣೆ ಮಾಡುವಾಗ "ಓಂ ಶ್ರೀ ಸೂರ್ಯದೇವಾಯ ನಮಃ" ಅನ್ನುವ ಮಂತ್ರವನ್ನು ಹೇಳಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಉತ್ಪನ್ನ ಏಕಾದಶಿಯ ಇನ್ನೊಂದು ಹೆಸರೇನು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ, ಉತ್ಪತ್ತಿ ಏಕಾದಶಿ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಗಾಯತ್ರಿ ದೇವಿ. ಗಾಯತ್ರಿ ದೇವಿಯವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಇವತ್ತು ಸೂರ್ಯದೇವರು ಯಾವ ರಾಶಿಯಿಂದ ವೃಶ್ಚಿಕ ರಾಶಿಗೆ ಹೋಗುತ್ತಿದ್ದಾರೆ? ಎ ಮೇಷರಾಶಿಯಿಂದ, ಬಿ ವೃಷಭ ರಾಶಿಯಿಂದ, ಸಿ ತುಲಾ ರಾಶಿಯಿಂದ, ಡಿ ಕನ್ಯಾ ರಾಶಿಯಿಂದ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ವೃಶ್ಚಿಕ ಸಂಕ್ರಾಂತಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ "ಓಂ ಶ್ರೀ ದಿವಾಕರಾಯ ನಮಃ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನಿಂದ ಪೂಜೆಗೆ ಬೆಳ್ಳಿ ತಟ್ಟೆಯನ್ನು ಖರೀದಿಸಲು ಇಚ್ಛಿಸಿದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಬೆಳ್ಳಿ ತಟ್ಟೆಯನ್ನು ಖರೀದಿಸಬಹುದು. कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्द ಶ್ರೀ ಕೃಷ್ಣ ಜ್ಯೋತಿಷ್ಯಾಲಯ, ಉಡುಪಿಯ ಪ್ರಖ್ಯಾತ ಜ್ಯೋತಿಷ್ಯ ವಿದ್ವಾಂಸರು ದೈವಜ್ಞ ಶ್ರೀ ವಿದ್ಯಾತೀರ್ಥ ಪ್ರಸನ್ನ ಭಟ್. ನಿಮ್ಮ ಸಮಸ್ಯೆ ಯಾವುದೇ ಇದ್ದರೂ ತುಳುನಾಡಿನ ದೈವಾರಾಧನೆಯಿಂದ ಹಾಗೂ ಶ್ರೀಕೃಷ್ಣ ದೈವಿಕ ಶಕ್ತಿಯಿಂದ ಶಾಶ್ವತ ಪರಿಹಾರ ಮಾಡಿಕೊಡುತ್ತಾರೆ. ॐ ऐहि सूर्यसहस्रांशो तेजो राशे जगत्पते, अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐहि सूर्यसहस्रांशो तेजो राशे जगत्पते, अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐहि सूर्यसहस्रांशो तेजो राशे जगत्पते, अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐहि सूर्यसहस्रांशो तेजो राशे जगत्पते, अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐहि सूर्यसहस्रांशो तेजो राशे जगत्पते, अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐहि सूर्यसहस्रांशो तेजो राशे जगत्पते, अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐहि सूर्यसहस्रांशो तेजो राशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या। गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो। तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजोराशे जगत्पते। अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः। ॐ ऐः सूर्यसहस्रांशो तेजो राशे जगत्पते अनुकम्पये मां भक्त्या गृहाणार्घय दिवाकरः।